हनुमन्तं हलायुधं पञ्चकव्यसमरनित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं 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 हनुमन्तं हलायुधं पञ्चकव्यसमरनित्यं घोरसङ्कटनाशनम्
ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकव्यसमरे नित्यं
घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं
पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं
हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ
ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं व्यसमरे नित्यं घोरसङ्कटनाशनम्